हरेः ॐ श्री गुरुभ्यो नमः। श्री परमगुरुभ्यो नमः। श्री परात्परगुरुभ्यो नमः। श्री परमेष्ठे गुरुभ्यो नमः। श्री सोशाखा गुरुभ्यो नमः। श्री काण्वशाखा गुरुभ्यो नमः। सर्वेभ्यो गुरुवर्गेभ्यो नमो नमः। वन्देऽहं मङ्गलात्मानं भासदुवं वेदविग्रहं याज्ञवैक्यं मुनिश्रेष्ठं कृष्णं हरिहरप्रभः। जितेन्द्रियं जितक्रोधः सदा ध्यानपरायणम् आनन्दं निलयं वन्दे योगानन्दमुनीश्वरं। वेदान्तवेद्यं सकलागमैद्यं दया सुधा सिन्धोरनन्तरूपं श्रीयाज्ञवैक्यं परिपूर्णचन्द्रं श्रीमद्गुरो नित्यमहं नमामि। गणनाथः सरस्वती रविशुक्रो बृहस्पति पञ्चैतानि स्मरं नित्यो वेदवाणि प्रवर्तते। वन्दे श्री शारदां देवी विष्णादि पञ्चदेवताः गुरुं च रामचन्द्रं च वासुदेवाभिधानकं। वेदः शिव शिवो वेदो वेदध्यायि सदा शिव तस्मान्नित्यप्रयुक्तेन वेद एव सदा पठेत्। हरेः ॐ गणानां त्वा गणपतिं हवामहे प्रियाणां त्वा प्रियपतिं हवामहे निधीनां त्वा।